सुनिष्ठितं ज्ञेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यासितः सम्यग् उभयोर्विन्दते फलं यत् सांख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च य पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तामयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेण निदक्ष्यते योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्वविता पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्यन् गच्छन् सुपन् पन्श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन्नपि शन्नपि इन्द्रियाद्रेष्टु वर्तन्ते द्रायन् ब्रह्मण्यां ध्याय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वामशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तकामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजते प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन दूरदज्ञानं येषां साम्ये स्थितं मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्ध्यस्तदात्मानं तन्निष्ठास्तात्परायणाः गच्छन्ति पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनिचैव च पाकर्षे पण्डितः समदर्शिनः इहैव ते चित्सर्गो येषां साम्ये स्थितं मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं न प्रहिष्यत् प्रियं प्राप्यं नोद्विजित् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः हरि ओं श्री गुरुर्भ्यो